স্বাগতম মন্ত্রতন্ত্র শক্তির আজকের বিশেষ পর্বে। আজ আমরা এমন এক পবিত্র শক্তির কথা বলবো যে শক্তি জীবনে দুর্ভাগ্য দূর করে, অন্ধকার কাটিয়ে আলো নিয়ে আসে। বন্ধুগণ, আমাদের জীবনে কখনো কখনো এমন সময় আসে যখন সব পথ বন্ধ, সব কাজ আটকে যায়, পরিবারে অশান্তি, মনে অসহায়, চাকরি নেই, টাকা নেই, মাথার উপর সমস্যার পাহাড়। অনেকেই জানেন না এই সব বাঁধার পিছনে অনেক সময় থাকে শনিদেবের কঠোর কর্মশক্তি। কিন্তু মনে রাখবেন, শনিদেব শাস্তি দেন না, তিনি সংশোধন করেন। তিনি ভুলের পথ থেকে মানুষকে সঠিক পথে আনেন। তাই আজকের ভিডিওতে আমরা আপনাদের নিয়ে যাব শনিদেবের সেই ন্যায়ের শক্তির গভীরে, তার জন্ম, তার শক্তি, তার রহস্য, তার উপকারিতা, আর শেষে আপনাদের শোনাবো সেই শক্তিশালী মন্ত্রটি যা নিয়মিত জপ করলে জীবন বদলে যায়। তাই ভিডিওর শেষ পর্যন্ত মন দিয়ে শুনুন, কারণ আজকের মন্ত্র হলো মন্ত্রতন্ত্র শক্তি চ্যানেলের দর্শকদের জন্য একটি বিশেষ আশীর্বাদ। শনিদেব নীল আলোর দেবতা, ধৈর্য, ন্যায়, কর্মফলের প্রতীক। তিনি সূর্যদেবের পুত্র ছায়াদেবীর গর্ভে জন্মগ্রহণ করে। তিনি পৃথিবীতে তপস্যা, সাধনা ও ন্যায় শক্তি ধারণ করেন। তিনি যমদেবের বড় ভাই। যম ন্যায় দেন মৃত্যুর পর, আর শনি ন্যায় দেন জীবনে। শনি কখনো কারুর শত্রু নন, তিনি ভুল পথকে থামিয়ে দেন এবং কঠোর পরিশ্রমের ফল মানুষকে ফিরিয়ে দেন। আপনি যদি বর্তমানে কষ্টে থাকেন, জীবনে উন্নতি না হয়, মন ভেঙে যায়, পরিবারে অশান্তি থাকে, তাহলে আপনার জীবনে শনিদেবের শক্তি অত্যন্ত প্রয়োজন। শনিদেবের মহামন্ত্র জপ করলে দুর্ভাগ্য কেটে যায়, আটকে থাকা কাজ গতি পায়, চাকরি, ব্যবসা ও কেরিয়ারে উন্নতি আসে, মানসিক চাপ কমে, নেতিবাচক শক্তি দূর হয়, পরিবারে শান্তি আসে, শনি দোষ, সাড়ে সাতি, মহাদশার কষ্ট কমতে থাকে, আত্মবিশ্বাস বাড়ে, জীবনে নতুন শুরু করার শক্তি আসে। আপনি এখন প্রস্তুত শনিদেবের সেই শক্তিশালী মন্ত্র গ্রহণ করার জন্য? চোখ বন্ধ করুন, গভীর শ্বাস নিন, মনকে শান্ত করুন। এবার আমরা প্রবেশ করছি আজকের সেই পবিত্র মন্ত্রে, যা যুগ যুগ ধরে মানুষের জীবন পরিবর্তন করে এসেছে। এই মন্ত্র শনিদেবের মহাশক্তি আপনার জীবনে প্রবাহিত করবে। শান্ত থাকুন, মনকে স্থির করুন। এবার শুনুন মন্ত্রটি। মন্ত্রটি পাঠ করা হচ্ছে। নীলাঞ্জনা সমভাসং রবিপুত্রং যমগ্রজম ছায়ামার্তণ্ড সম্ভূতম তম নমামি শনৈশ্চরম। নীলাঞ্জনা সমভাসং রবিপুত্রং যমগ্রজম ছায়ামার্তণ্ড সম্ভূতম तं नमामि शनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। नीलाञ्जना समोभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरं। नीलाञ्जना समोभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनासमोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्ड सम्भूतं तं नमामि स्वनैश्चरम्। नीलाञ्जना समोभास्वं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरम्। नीलाञ्जना समोभास्वं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरम्। नीलाञ्जना समोभास्वं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरम्। नीलाञ्जना समोभास्वं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरम्। नीलाञ्जना समोभास्वं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरम्। नीलाञ्जना समोभास्वं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरम्। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरम्। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं। रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जनासमोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जनासमोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जनासमोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जनासमोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जनासमोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जनासमोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जनासमोभासं रविपुत्रं यमग्रजं छायामार्तण्डसम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जनासमोभास्वं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं। तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्ड सम्भूतं तं नमामि स्वनैश्वरं। नीलाञ्जना समोभासं रविपुत्रं जमग्रजं छायामार्तण्ड सम्भूतं तं नमामि स्वनैश्चरं। नीलाञ्जना समोभास्वं रविपुत्रं जमाग्रजं छायामार्तण्डसम्भूतं तं নমামি স্বনৈশ্বরম। এই মন্ত্রে আমরা শনিদেবকে তার প্রকৃত রূপে আহ্বান করি। তিনি নীল আলোর মতো দীপ্তিমান, তিনি সূর্যের পুত্র, তিনি ছায়া দেবীর কোলে জন্মগ্রহণকারী, তিনি ন্যায়ের দেবতা, কর্মের বিচারক। এই মন্ত্র জপ মানেই আপনার ভিতরের অন্ধকার কাটিয়ে শক্তি, ধৈর্য ও স্থিরতা জাগ্রত করা। শনিবার বা প্রতিদিন ভোরে তিল বা সর্ষের তেলের প্রদীপ জ্বালান, পশ্চিম মুখ করে বসুন, 21 বা 108 বার মন্ত্র উচ্চারণ করুন। শেষে পাখিদের খাবার দিন। নিজের মনে বিশ্বাস রাখুন, আমি শক্তিশালী, শনিদেব আমার উপর কৃপা করছেন। বন্ধুগণ, আজকের এই পবিত্র মন্ত্র আপনাদের জীবনে শান্তি, সাফল্য ও স্থিতি বয়ে আনুক, এই প্রার্থনা করি। এটি ছিল আপনাদের নিজের চ্যানেল মন্ত্রতন্ত্র শক্তির বিশেষ আশীর্বাদ পর্ব। যদি ভিডিওটি ভালো লাগে লাইক দিন, শেয়ার করুন এবং অবশ্যই মন্ত্রতন্ত্র শক্তি চ্যানেলটি সাবস্ক্রাইব করুন, কারণ এখানে প্রতিটি ভিডিও আপনার আধ্যাত্মিক উন্নতির উদ্দেশ্যে তৈরি করা হয়। আগামী পর্বে আবার দেখা হবে আরও শক্তিশালী মন্ত্র ও সাধনার সঙ্গে। ততক্ষণ পর্যন্ত জয় শনিদেব।